सत्राजितस्वमतलोब्धवदर्कलब्धं दिव्यं समन्तकमणिं भगवन्नयाचीः तत्कारणं बहुविधं मम भाति नूनं तस्यात्मजां त्वयि रथां चलतो विवोढुम् अदत्तं तं तुभ्यं मणिवरमनेनाल्पमनसा प्रसेनस्तद्भ्राता गलभुवि वहन् प्राप मृगयाम् अहन्नीनं सिंहो मणिमहसि मांसभ्रमवशात् कपीन्द्रस्त्वं हत्वा मणिमपि च बालाय ददिवान् शशंसो सत्राजिद्गिरमनुजना त्वां मणिहरं जनानां पीयूषं भवति गुणिनां दोषकणिकाः तत्सर्वज्ञोऽपि स्वजनसहितो मार्गणपरः प्रसेनं तं दृष्ट्वा हरिमपि गतो भो कपिकुहां भवन्तमवितर्कयन्नतिवयाः स्वयं जाम्बवान् मुकुन्दशरणं हि मां कैहरोद्धुमित्यालपन् विभो रघुपते हरे जय जयेत्यलं मुष्टिभिः चिरं तव समर्चनं व्यदितभक्तचूडामणिः बोद्ध्वा तेन दत्तां नवरमणिं वरमणिं च परिगृह्णन् अनुगृह्णन्नमुमागाः सपदि च सत्राजिते मणिं प्रादाः तदनु सकलु व्रीडालोलो विलोलविलोचनां दुहितरमहो धीमान् भामं गिरैव परार्पिताम् अदितमणिना तुभ्यं लभ्यं समेत्य भवानपि प्रमुदितमनास्तस्मै वादान्मणिगहनाशयः व्रीडाकुलां रमयति त्वयि सत्यभामां कौन्तेयदाह कथयाथ कुरुन् प्रयाते हि गान्धिनेयकृतवर्मगिरा निपात्या सत्राजितं शतधनोर्मणिमाजहार शोकात् कुरूनुपगतामवलोक्य कान्तां हत्वा धृतं शतधनुं समहर्षयस्तां रत्ने सशङ्क इव मैथिलगेहमेत्या रामो गदां समशिशिक्षतदार्तराष्ट्रम् अक्रूर एष भगवन् भवदिच्छयैव सत्राजितः कुचरितस्य युयोजहिंसाम् अक्रूरतो मणिमनावृतवान् पुनस्त्वं तस्यैव भूतिमुपधातुमिति ब्रुवन्ति भक्तस्त्वयि स्थिरतरः हि कान्तिनेयाम् स्वस्यैव कापकमतिः कथमीश जाता विज्ञानवान् प्रशमवान् अहमित्युदीर्णं गर्वं ध्रुवं शमयितुं भवता कृतैव यातं भयेन कृतवर्मयुतं पुनस्तं आहूय तद्विनिहितं च मणिं प्रकाश्य तत्रैव सूरतधरे विनिधाय तुष्यन् भामाकुचान्तरशयः पवनेशपायाः भामाकुचान्तरशयः पवनेशपायाः सत्राजित